श्री विष्णु अष्टोत्तर शतनाम स्तोत्रम। प्रिय भक्तों, जगत के पालनहार श्री हरि विष्णु के पावन 108 दिव्य नाम जो भी नित्य श्रवण करता है या इसका पाठ करता है, उसके जीवन से सृष्टि के बड़े से बड़े दुखों का, बड़े से बड़े संकटों का, सभी प्रकार का शोक, दुख और दरिद्रता का पल भर में भगवान श्री हरि विष्णु अंत कर देते हैं। भगवान श्री हरि विष्णु सृष्टि के कण कण में समाये हुए हैं, जो अपने भक्तों की पुकार को शीघ्र ही श्रवण करके दौड़े हुए चले जाते हैं और अपने भक्तों के संपूर्ण संकटों को अपने सुदर्शन चक्र से शीघ्रातिशीघ्र अंत कर देते हैं। भगवान श्री हरि विष्णु करुणा के सागर हैं, परम दयालु हैं। ऐसे जगतपति, जगत पिता, जगदाधार भगवान श्री हरि विष्णु के ये दिव्य 108 नाम श्री विष्णु अष्टोत्तर शतनाम में समाहित हैं। इनमें से एक एक नाम परम कल्याणकारी तथा शीघ्र ही मनुष्य की हर मनोकामना को पूर्ण करने वाला है। इसीलिए आप सभी भक्तों से निवेदन है कि इस पावन स्तोत्र को नित्य श्रद्धा और भक्ति के साथ में अवश्य श्रवण करें। ऐसे ही सुंदर सुंदर स्तोत्र हम आपके लिए लेकर के आते रहते हैं। इसलिए हमारे इस चैनल के लिए सब्सक्राइब अवश्य करें। वीडियो यदि पसंद आए तो दिल से लाइक करें और कमेंट में जय श्री हरि नारायण अवश्य लिखें। आइए श्रवण करते हैं। ओम नमो भगवते वासुदेवाय। श्री विष्णु अष्टोत्तर शतनाम स्तोत्रम। अष्टोत्तर शतम नाम्नां विष्णोरतुल तेजसः यस्य श्रवण मात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धुर् आदिदेवोदिते स्तुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितो रसको नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः। कौसल्यानन्दना श्रीमान् राक्षसः कुलनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जय रूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेष सायी पन्नगारी वाहनो विष्टरस्रवः। माधवो मथुरानाथो मुकुन्दो मोहनासनः। दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः। सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः।
नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवोज्जितरि पुरुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीसः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुर् आदिदेवोदितिस्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवोज्जितरि पुरुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीसः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं
नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुर् आदिदेवोदितिस्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांबरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दना श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सौम्यसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरि पुरुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः
यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धुर् आदिदेवोदितिस्तुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतांबरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः। कौसल्यानन्दना श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जय रूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः। माधवो मथुरानाथो मुकुन्दो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः। सौम्यसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः। हयग्रीवो जितरि पुरुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः। यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः। इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम्। सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं। प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धुर् आदिदेवोदितिस्तुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी
वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांबरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दना श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सौम्यसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरि पुरुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुर् आदिदेवोदितिस्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांबरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्
सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दना श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेष साई पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सौम्यसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवोज्जितरि पुरुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीसः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुर् आदिदेवोदितिस्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दना श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेष साई पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो
मुकुन्दो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सौम्यसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरि पुरुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीसः सर्वाधारः सनातनः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुर् आदिदेवोदितिस्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दना श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सौम्यसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरि पुरुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीसः सर्वाधारः सनातनः सौम्यप्रदः स्रष्टा
विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धुर् आदिदेवोदितिस्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांबरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दना श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सौम्यसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरि पुरुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं
प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां रासयः सिद्धिमाप्नुयात्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धुर् आदिदेवोदिते स्तुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः। कौसल्यानन्दना श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जय रूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः। माधवो मथुरानाथो मुकुन्दो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः। सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः। हयग्रीवो जितरि पुरुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः। यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः। इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम्। सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं। प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां रासयः सिद्धिमाप्नुयात्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धुर् आदिदेवोदिते स्तुतः। पुण्डरीकः परानन्दः
परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सौम्यसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरि पुरुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्